श्री जीरापल्ली पार्श्व स्तव नामक षष्ठम स्मरण छठू स्मरण। ओम नमो देव देवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणीन्द्र पद्मावत्यर्चिताङ्घ्रये शुद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विघट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेभिधा स्तंभय स्तंभय स्वाहाशनकोटिनमस्कृत अधिमत्कर्मणां दूरा दापतन्तिर्विडम्बनः नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदं तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षीप ओम स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वश्यास्तस्याखिलश्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भः संभवं भयं क्षयं प्रयाति श्रीपार्श्व नामस्मरणमात्रतः यथा नादमयो योगी तथा चेतन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनः स्तुतः श्रीमेरुतुङ्गसूरिस्तात् सर्वसिद्धिप्रदायकः जीरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितम् सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकं श्रीमेरुतुङ्गसूरीन्द्रः श्रीमत्पार्श्वप्रभुः पुरः ध्यानस्थितं हृदि ध्यायन् सर्वसिद्धिं लभे ध्रुवम् इति श्रीमेरुतुङ्गसूरी विरचितं जीरापल्ली पार्श्वस्तवनामकं षष्ठं स्मरणं सम्पूर्णम्।